नमो नमः। मम नाम प्रियंका बारी। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिवपरिसरे शिक्षाशास्त्री द्वितीयवर्षीया छात्रा अस्मि। अद्य मम चर्चाया विषयः अस्ति योगस्य स्वरूपं, महत्त्वं आउ क्षेत्राणि। शारीरिकशिक्षया क्षेत्राणि। योगस्य स्वरूपं। योगस्य परिभाषा। ऐतिहासिकरूपेण इदं कथनं काठिन्यं वर्तते यत् साम्प्रतं भारते योगविद्यायाः आविर्भावः जातः। योगविद्यायाः आविर्भावविषये अनेकेषु ग्रन्थेषु यथाकालं प्रतिपादितं समुपलभ्यते। अतः आवहकालात् इयं विद्या प्रचलने प्रकाशने च आसीत्। इयं विद्या विश्वे सर्वान् प्राणिनः अनुप्राणितवती। अनेन विद्या एव अनेकश्रियं सर्वविधं लक्ष्यं मार्गदर्शनं च प्राप्नुवन्तः। योगस्य सामान्यता। सामान्यरूपेण योगस्य अर्थः भवति मेलनं, योजनं, समाधिः, संयमं वा। संस्कृतव्याकरण अनुसारम् अनेकः धातुभिः योगशब्दः निष्पद्यते यथा युजिर् योगे, युज् समाधौ, युज् संयमे। योगस्य परिभाषा। नानाग्रन्थेषु योगस्य वर्णनं प्राप्ते अनेक आचार्याः च यथाकालं परिस्थिति अनुगुणं योगं वर्णयन्ति च प्रतिपादयन्ति। पतञ्जलि अनुसारं योगः चित्तवृत्तिनिरोधः। वेदान्तदर्शन अनुसारं जीवात्मना परमात्मनः सम्पूर्णं मेलनं योगः। गीतानुसारे योगः कर्मसु कौशलं समत्वं योगः। आगम अनुसारं शिवशक्तयोः ज्ञानमेव योगः। बौद्धधर्मानुसारं कुशलचित्तः एकाग्रता योगः। स्वामी विवेकानन्द अनुसारं योगः कश्चन अनुश्लिष्टः अभ्यासः वर्तते येन आत्मसाक्षात्कारः सम्भवति। अस्मिन् कार्ये बहूनां वर्षाणाम् अभ्यासः अधिकारानुसारं यथा योग्य अभ्यासः च लक्ष्यसिद्धान्तः भवितुम् अर्हति। योगस्य महत्त्वम्। एकत्व बहुत्वस्य यथार्थसम्बन्धपरिज्ञानाय सर्वे अपि स्वस्थितेः परिज्ञानेन योगस्य परम उपयोगः स्वज्ञानाय उपयोगं कर्तुं प्रभवन्ति। ईश्वरीयस्वरूपं ज्ञानं वास्तविकसत्यज्ञानं च महत्त्वपूर्णं भवति इति प्रतिपादति। निरन्तरम् ईश्वरज्ञानाय प्रेरितभूत्वा मायावादमनुष्य यथार्थं प्रकृतिस्वरूपं मायामुक्तं बाह्यजगतम् एकत्वम् आत्मानं मुक्तं स्वभावं विचारयति। स्वीययथार्थस्वरूपेण परिज्ञानाय कुत्रापि सामाजिकपरिप्रेक्ष्ये प्रेरितः न भवति। योगः पुरुषार्थचतुष्टयस्य प्राप्तये महत्त्वपूर्णां भूमिकां निर्वहति। आश्रमचतुष्टयस्य विषये चिन्तनाय अवसरमपि लभ्यते। मानवजीवने योगस्य महत्त्वम् अस्ति यत् सहजतया आसनानां कौशलं सम्पादनं। शारीरिकशिक्षायाः क्षेत्राणि। क्रीडाक्षेत्रे नानाप्रकारेण मानसिक, शारीरिक, सामाजिक, नैतिकविकासाय क्रीडानाम् आयोजनं विद्यते। शारीरिकशिक्षा किञ्चन विस्तृतं क्षेत्रम् अस्ति यत्र हि निम्नलिखितं विस्तृतं क्षेत्रम् अस्ति यथा क्रीडा। शारीरिकशिक्षायाः विकासे मूलतः क्रीडाद्वयं विद्यते। प्रथमं दलीयक्रीडा यथा हॉकी, फुटबॉल, खोखो, क्रिकेट। द्वितीयं भवति व्यक्तिगतक्रीडा यथा एथलेटिक्, डिस्कस् थ्रो, लॉन्ग जंप, हाई जंप, कुस्ती, धनुर्विद्या प्रभृतयः। आत्मरक्षणक्रिया यथा शिबिरं, लम्बभ्रमणं, दण्डभ्रमणं, मनोरञ्जनात्मकक्रिया, प्राकृतिकदर्शनं, शैक्षिकयात्रा, गुरुकुलदर्शनं प्रभृतयः। यौगिकक्रिया
आसनं प्राणायामं क्रिया प्रभृतयः। पूरकक्रियामध्ये परिष्कारात्मकक्रिया तरणसम्बद्धक्रिया। अत्र हि तरण यानचालनं जलक्रीडा च इत्यादयः क्रीडा अत्र अन्तर्भवन्ति। नृत्यं हि संस्कृतिसमाजयोः सूचकः अस्ति। यथा व्यायामात्मकनृत्यम् अनेकनृत्येन पर्याप्तमात्रायां व्यायामः विधीयते। लोकनृत्यं प्रत्येकक्षेत्रे विभिन्नप्रकाराः अपि नृत्यानि दृश्यते। प्रत्येकं प्रदेशस्य लोकनृत्यं भिन्नभिन्नमपि भवति, तथा भाङ्गडा गरबा इत्यादयः। धन्यवादः।